श्रीचन्द्रघण्टा स्तोत्र। आपदुद्धधयि त्वं हि आधाशक्तिः शुभा पराम्। अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीम्। धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छा मयि ऐश्वर्यदायिनीम्। सौभाग्यरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। आपदुद्धधयि त्वं हि आधाशक्तिः शुभा पराम्। अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीम्। धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छा मयि ऐश्वर्यदायिनीम्। सौभाग्यरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। आपदुद्धधयि त्वं हि आधाशक्तिः शुभा पराम्। अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीम्। धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छा मयि ऐश्वर्यदायिनीम्। सौभाग्यरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। आपदुद्धधयि त्वं हि आधाशक्तिः शुभा पराम्। अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीम्। धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छा मयि ऐश्वर्यदायिनीम्। सौभाग्यरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। आपदुद्धधयि त्वं हि आधाशक्तिः शुभा पराम्। अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीम्। धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छा मयि ऐश्वर्यदायिनीम्। सौभाग्यरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। आपदुद्धधयि त्वं हि आधाशक्तिः शुभा पराम्। अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीम्। धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छा मयि ऐश्वर्यदायिनीम्। सौभाग्यरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। आपदुद्धधयि त्वं हि आधाशक्तिः शुभा पराम्। अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीम्। धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छा मयि ऐश्वर्यदायिनीम्। सौभाग्यरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। आपदुद्धधयि त्वं हि आधाशक्तिः शुभा पराम्। अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री
इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छा मयि ऐश्वर्यदायिनीं सौभाग्यरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धधयि त्वं हि आधाशक्तिः शुभा पराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छा मयि ऐश्वर्यदायिनीं सौभाग्यरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धधयि त्वं हि आधाशक्तिः शुभा पराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छा मयि ऐश्वर्यदायिनीं सौभाग्यरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धधयि त्वं हि आधाशक्तिः शुभा पराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छा मयि ऐश्वर्यदायिनीं सौभाग्यरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धधयि त्वं हि आधाशक्तिः शुभा पराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छा मयि ऐश्वर्यदायिनीं सौभाग्यरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धधयि त्वं हि आधाशक्तिः शुभा पराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छा मयि ऐश्वर्यदायिनीं सौभाग्यरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धधयि त्वं हि आधाशक्तिः शुभा पराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छा मयि ऐश्वर्यदायिनीं सौभाग्यरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धधयि त्वं हि आधाशक्तिः शुभा पराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छा मयि ऐश्वर्यदायिनीं सौभाग्यरोग्यदायिनी
चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धधयि त्वं हि आधाशक्तिः शुभा पराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छा मयि ऐश्वर्यदायिनीं सौभाग्यरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धधयि त्वं हि आधाशक्तिः शुभा पराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छा मयि ऐश्वर्यदायिनीं सौभाग्यरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धधयि त्वं हि आधाशक्तिः शुभा पराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छा मयि ऐश्वर्यदायिनीं सौभाग्यरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धधयि त्वं हि आधाशक्तिः शुभा पराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छा मयि ऐश्वर्यदायिनीं सौभाग्यरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धधयि त्वं हि आधाशक्तिः शुभा पराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छा मयि ऐश्वर्यदायिनीं सौभाग्यरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धधयि त्वं हि आधाशक्तिः शुभा पराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छा मयि ऐश्वर्यदायिनीं सौभाग्यरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धधयि त्वं हि आधाशक्तिः शुभा पराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छा मयि ऐश्वर्यदायिनीं सौभाग्यरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धधयि त्वं हि आधाशक्तिः शुभा पराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री
इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छा मयि ऐश्वर्यदायिनीं सौभाग्यरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धधयि त्वं हि आधाशक्तिः शुभा पराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छा मयि ऐश्वर्यदायिनीं सौभाग्यरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धधयि त्वं हि आधाशक्तिः शुभा पराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छा मयि ऐश्वर्यदायिनीं सौभाग्यरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धधयि त्वं हि आधाशक्तिः शुभा पराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छा मयि ऐश्वर्यदायिनीं सौभाग्यरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धधयि त्वं हि आधाशक्तिः शुभा पराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छा मयि ऐश्वर्यदायिनीं सौभाग्यरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धधयि त्वं हि आधाशक्तिः शुभा पराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छा मयि ऐश्वर्यदायिनीं सौभाग्यरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्